ओके। ओ श्री गुरुभ्यो नमः। ओम श्री परमात्मने नमः। अथ दशमोऽध्यायः विभूतियोगः। श्री भगवानुवाच भूय एव महाभागो शृणु मे परमं वचः यत्तेऽहं प्रीयमाणाय वक्ष्यामि हितकाम्यया न मे विदुःशुरगणाः प्रभवन्नमघर्षयः अगमादिर्हि देवानां महर्षीणां च सर्वशः यो मामजमनादिं च वेत्ति लोकमहेश्वरम् असम्मूढः समर्थ्येषु सर्वपापैः प्रमुच्यते बुद्धिर्ज्ञाननमः सम्मोहः क्षमा सत्यन्तमः समः सुखं दुःखं भवो भावः भयं चापयमेव च अहिंसा समदा दुष्टिः तपोदानयशो यशः भवति भावा भूतानां मत्त एव पृथग्विताः महर्षयः शब्दपूर्वे चत्वारो मनवस्तथा मद्भावा मानसा जाताः येषां लोक इमाः प्रजाः येथा विभूतियै योगं च ममो यो वेत्ति तत्त्वतः सोऽविगम्बेन योगेन युज्यते नात्र संशयः अहं सर्वस्य प्रभवः मत्तः सर्वं प्रवर्तते इति मत्वा भजन्ते मां भूता भावसमन्विताः मच्चित्ता मद्गतप्राणाः बोधयन्तः परस्परं घटयन्तश्च मां नित्यं तुष्यन्ति च रमन्ति च देशां सततयुक्तानां भजतां प्रीतिपूर्वकं दधामि बुद्धियोगन्तं येन मामुभयान्ति ते देशामेवानुकम्पार्थम् अगमज्ञानजन्तमः नाशयाम्यात्मभावस्तग नानाधीपेन भास्वता। अर्जुन उवाच परं ब्रह्म परं धाम पवित्रं परमं भवान् पुरुषं शाश्वतं दिव्यम् आदिदेवमजं विभुम् आगुस्त्वां मृषयः सर्वे देवर्षिर्नारदस्तथा असितो देवलो व्यासः स्वयं चैव प्रवीशिमे सर्वमेतत्कृतं मन्ये यन्मां वदसि केशव न हि ते भगवन् व्यक्तिं विदुर्देवानदानवाः स्वयमेवात्मनात्मानं वेत्तत्वं पुरुषोत्तम भूतभावन भूतेश देवदेव जगत्पते वक्तुमर्हस्य शेषेण दिव्या ह्यात्मविभूतयः याभिर्विभूतिभिर्लोकान् इमां स्थव्याप्य तिष्ठसि कतौ विद्यामगैर्योगिन् त्वां सता परिचिन्तयन् केषु केषु च भावेषु चिन्त्योऽसि भगवन्मया विस्तरेणात्मनो योगं विभूतिं च जनार्दन भूयः कथय तृप्तिर्हि शृण्वतो नास्ति मे मृतम्। श्रीभगवानुवाच
अन्तते कथयिष्यामि दिव्या ह्यात्मविभूतयः प्रधान्यतः कुरुष्येष्ठ नास्त्यन्तो विस्तरस्य मे अहमात्मा गुडाकेशग सर्वभूताशयस्थितः अकमातिस्य च भूतानामन्द एव च आदित्यानामगौ विष्णुः ज्योतिषां रविरंशुमान् मरीचिर्मरुतामस्मि नक्षत्राणामगं शशी वेदानां सामवेदोऽस्मि देवानामस्मि वासवः इन्द्रियाणां मनश्चास्मि भूतानामस्मि चेतना रुद्राणां शङ्करश्चास्मि विद्येशो यक्षरक्षसां वसूनां भावगश्चास्मि मेरुशिखरिणामहम् प्रोदसाञ्च मुख्यं मां विद्धि पार्थ बृहस्पतिं सेनानीनामगं स्कन्दः सरसामस्मि सागरः मगर्षीणां भ्रुरगं ग्रामस्म्येकमक्षरं यज्ञानं च जपयज्ञोऽस्मि स्थावराणां हिमालयः अस्वस्थः सर्ववृक्षाणां देवर्षीणां च नारदः गन्धर्वाणां च चित्ररथः सिद्धानां कपिलो मुनिः उच्चैश्रवसमस्वानां विद्धि मामृतोद्भवम् ऐरावतं गजेन्द्राणां नरणाञ्च नराधिपम् आयुधानामगौ वज्रं धेनुनामस्मि कामधुक् प्रजनश्चास्मि गन्धर्वः सर्पाणामस्मि वासुकिः अनन्तश्चास्मि नागानां वरुणो सामगं पितॄणामर्यमा चास्मि यमः संयमतामहं प्रह्लादश्चास्मि दैत्यानां कालः कलयतामहं मृगाणां च मृगेन्द्रोऽहं वैनतेयश्च पक्षिणां पवनः पवतामस्मि रामः शस्त्रभृतामहम् जसानां मकरश्चास्मि स्रोतसामस्मि जाह्नवी सर्गाणाम् आदिरन्तश्च मध्यं चैवाहमर्जुन अध्यात्मविद्या विद्यानां वातः प्रवततामहम् अक्षराणां कारोऽस्मि त्वन्तः सामसि कस्य च अगमे वाक्षयः कालः धाताहं विश्वतो मुखः मृत्युः सर्वहरश्चागम् उद्भवश्च भविष्यतां कीर्तिक्षीर्वाक्षनारीणां स्मृतिर्मेधा तृतिः क्षमा बृहत्सामा तथा साम्नां गायत्री छन्दसामगं मासानां मार्गशीर्षोऽहं ऋतूनां कुसुमाकरः द्यूतं चलयतामस्मि तेजस्विनामकं जयोऽस्मि व्यवसायोऽस्मि सत्त्वं सत्त्ववतामहं वृष्णीनां वासुदेवोऽस्मि
पाण्डवानां धनञ्जयः मुनीनाम् अव्यहव्यासः कवीनामुशना कविः दण्डो धमयतामस्मि नीतिरस्मि जिगीषतां मौनं चैवास्मि गुह्यानां नानन्नानवतामगम् यच्छाभि सर्वभूतानां बीजं ततहमर्जुन न तस्ति विना यत् स्यात् मया भूतं चराचरम् नान्दोऽस्ति मम दिव्यानां विभूतीनां परन्तप येष धूते शतः प्रोक्तः विभूते विस्तरो मया यत् विभूतिमत्सत्त्वं श्रीमातूर्जितमेव वा तत्तदेवाकच्छत्वं मम तेजों ससम्भवम् अथवा भगुनैतेन किं ज्ञानेन तवार्जुन विष्टभ्यागमितं कृष्णम् एकांशेन स्थितो जगत्। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे विभूतियोगो नाम दशमोऽध्यायः। ॐ श्री परमात्मने नमः। अथ एकादशोऽध्यायः विश्वरूपदर्शन योगः। अर्जुन उवाच मदनुग्रहाय परमं गुह्यमध्यात्मसंज्ञितम् यत् त्वयोक्तौ वचस्तेन मोहोऽयविगतो मम भवाप्ययौ हि भूतानां स्थितौ विस्तरशो मया त्वत्तः कमलपत्राक्ष माघात्म्यमभिचाव्ययम् एवमतत् यथातत्त्वम् आत्मानं परमेश्वर द्रष्टुमिच्छामि ते रूपम् ऐश्वरं पुरुषोत्तम मन्यसे यदि तच्छक्यं मया द्रष्टुमिति प्रभो योगेश्वर ततो मे त्वं दर्शयात्मानमव्ययम्। श्रीभगवानुवाच पश्य मे पार्थरूपाणि शतशोथसहस्रशः नानाविधानि दिव्यानि नानावर्णाकृतीनि च पश्यादित्यान् वसून् रुद्रान् अश्विनौ मरुतस्तथा भगून् यत्दृष्टपूर्वाणि पश्याश्चर्याणि भारत इगैकस्थं जगत्कृष्णं पश्याद्य सचराचरं मम ध्येये गुडाकेश यच्छान्यत् द्रष्टुमिच्छसि न तु मां शक्यसे द्रष्टुम् अनेनैव स्वचक्षुषा दिव्यं ददामि ते चक्षुः पश्य मे योगमैश्वरम्। सञ्जय उवाच एवमुक्त्वा ततो राजन् महायोगेश्वरो हरिः दर्शयामास पार्थाय परमं रूपमैश्वरम् अनेकवक्त्रनयनम् अनेकाद्भुतदर्शनम् अनेकदिव्याभरणम् दिव्यानेकोद्यतायुधम् दिव्यमाल्याम्बरधरम् दिव्यगन्धानुलेपनम्
सर्वाश्चर्यमयद्देवम् अनन्तौ विश्वतो मुखम् दिवि सूर्यसहस्रस्य भवेद्युगपदुत्थिता यदि भासदृशी सा स्यात् भासस्तस्य मगात्मनः तत्रैकस्तं जगत्कृष्णं प्रविभक्तमनेकधा अपश्यत् देवदेवस्य शरीरे पाण्डवस्तथा ततः स विस्मयाविष्टः हृष्टरोमा धनञ्जयः प्रणम्य शिरसा देवं कृताञ्जलिरभाषत अर्जुन उवाच पश्यामि देवां तव देवदेहे सर्वां तथा भूत विशेषसङ्घान् ब्रह्माणमीशं कमलासनस्थं ऋषीं स सर्वान् उरगांश्च दिव्यान् अनेकबाहुतरवक्त्रनेत्रं पश्यामि त्वां सर्वतोऽनन्तरूपं नान्दन्न मध्यन्न पुनस्तवादिं पश्यामि विश्वेश्वर विश्वरूप किरीटिनं गदिनं चक्रिणं च तेजोराशिं सर्वतो दीप्तिमन्तं पश्यामि त्वां दुर्निरीक्षयं समन्दात् दीप्तानलार्घद्युतिमप्रमेयं त्वमक्षरं परमं वेदितव्यं त्वमस्य विश्वस्य परन्निधानम् त्वमय्यः शाश्वत धर्मगोप्ता सनातनस्त्वं पुरुषो मतो मे अनादिमध्यान्तमनन्तवीर्यम् अनन्तभागं शशिसूर्यनेत्रं पश्यामि त्वां दीप्तहुताशवक्त्रं स्वतेजसा विश्वमितन्तपन्तम् ध्यावा पृथिव्योरितमन्तरं हि व्याप्तं त्वयैकेन दिशश्च सर्वाः दृष्ट्वाद्भुतं रूपमुत्क्रन्तवेदं लोकत्रयं प्रव्यथितं महात्मन् अमीहि त्वां शूरसङ्गा विशन्ति केशित्पीता प्राञ्जलयो कृणन्ति स्वस्तीत्युक्त्वा महर्षि सिद्धसङ्गाः त्वन्ति त्वां तुदिभिः पुष्कलाभिः रुद्रादित्या वसवो ये च सात्याः विश्वेश्विनौ मरुतश्चोष्मभाश्च गन्धर्व्ययक्षासुरसिद्धसङ्गाः वीक्षन्ते त्वां विस्मिताश्चैव सर्वे रूपं महत्ते बहुवक्त्रनेत्रं महाभागो बहुबाहुरुपातं बहुतरं भगुतं श्राकरालं दृष्ट्वा लोका प्रव्यथितास्तथाहम् न रूपस्परुशन् दीप्तमनेकवर्णं व्यक्ताननन्दीप्तविशालनेत्रं दृष्ट्वा हि त्वां प्रव्यथितान्तरात्मा धृतिर्न विन्दामि समं च विष्णो तं करालानि च ते मुखानि दृष्ट्वैव काला नलसन्निपानि दिशो न जाने न लभे च शर्म प्रसीद देवेश जगन्निवास अमी चत्वान् धृतराष्ट्रस्य पुत्राः सर्वे सहैव वनिपालसङ्गैः भीष्मद्रोणः सुतपुत्रस्तथासौ
सगास्मतियैरपि योतमुख्यैः वक्त्राणि ते त्वरमाना विशन्ति तंशाकरालानि भयानकानि केचित् विलग्ना दशनान्तरेषु सन्तृष्यन्ते शूर्णितैरुत्तमाङ्गैः यथा नदीनां बहवो भुवेगाः समुद्रमेवाभिमुखा त्रुवन्ति तथा तवामि नरलोकवीराः विशन्ति वक्त्राण्यभिवज्वलन्ति यथा प्रतिदीप्तं ज्वलनं पतङ्गाः विशन्ति नासाय समृद्धवेगाः तथैव नाशाय विशन्ति लोकाः तवापि वक्त्राणि समृद्धवेगाः लेलीह्यसे क्लसमानः समन्तात् लोकान् समग्रान् वतनैर्ज्वलद्भिः तेजोभिरापूर्य जगत्समग्रं भासस्तवोक्रा प्रतिबन्धि विष्णो आज्ञायिमेघो भवानुग्ररूपः नमोऽस्तु ते देववर प्रसीद विज्ञातुमिच्छामि भवन्तमात्यं न हि प्रजानामि तव प्रवृत्तिम्। श्रीभगवानुवाच कालोऽस्मि लोकक्षयकृत् प्रवृद्धः लोकान् समाहर्तुमिह प्रवृद्धः ऋथेभित्वान्न भविष्यन्ति सर्वे एव स्थिताः प्रत्यनीकेषु योधाः तस्मात् त्वमुत्तिष्ठ यशो लभस्व जित्वा शत्रुं भुङ्क्ष्व राज्यं समृद्धं मयैवैते निगताः पूर्वमेव निमित्तमात्रं भव सव्यसाचिन् द्रोणं च भीष्मं च जयद्रथं च कर्णं तथान्यानपि योधवीरान् मया हतांस्त्वं जहिमा व्यदिष्टाः युध्यस्वजेतासि रणे सबन्नान्। सञ्जय उवाच एतत् श्रुत्वा वचनं केशवस्य कृताञ्जलिर्वेप मानः किरीटी नमस्कृत्वा भूय एवागकृष्णं जगत्कथं भीत प्रणम्य। अर्जुन उवाच स्थानेन ऋषिकेश तव प्रकीर्त्या जगतः प्रकृष्यत् यनुरज्यते च रक्षांसि भीतानि दिशो त्रिवन्ति सर्वे नमस्यन्ति च सिद्धसङ्काः कस्माच्च तेने नमेरन्महात्मन् गरीयसे ब्रह्मणोऽप्यादिकर्त्रे अनन्तदेवेश जगन्निवास त्वमक्षरं सतसत् तत्परयत् त्वमादिदेवः पुरुषः प्राणः त्वमस्य विश्वस्य परन्निधानं वेत्तासि वेद्यं च परं च धाम त्वया ततौ विश्वमनन्तरूप वायुयमोऽग्निर्वरुणः शशाङ्कः प्रजापतिस्त्वं प्रपितामहश्च नमो नमस्तेऽस्तु सगश्च कृत्वक पुनश्च भूयोऽपि नमो नमस्ते। नमः पुरस्तात् ततः
पृष्ठतस्ते नमोऽस्तु ते सर्वत एव सर्व अनन्तवीर्यामिदविक्रमस्त्वं सर्वं समाप्नोषि ततोऽसि सर्वः सखेति मत्वा प्रसभयतु दुःखम् हे कृष्ण हे यादव हे सखेति अजानथा महिमानन्तवेतं मया प्रमदात् प्रणयेन वापि यच्छावकाशात्तमसत्कृतोऽसि विगारसय्या शनभोजनेषु एकोऽथाप्यच्युत तत्समक्षम् तत्क्षामये त्वा मघमप्रमेयं पितासि लोकस्य चराचरस्य त्वमस्य भूष्यश्च गुरुर्गरीयान् न त्वत्समोऽसत्यप्यदि न त्वत्समोऽस्त्यप्यधिगः कुतोऽन्यग लोकत्रयप्रतिमप्रभावग तस्मात् प्रणम्य प्रणिधाय कायं प्रसादये त्वामहमीशमीड्यं पितेव पुत्रस्य सखेव सख्युः प्रियप्रियायार्हसि देव सोढुम् अतृष्टपूर्वं दिशितोऽस्मि दृष्ट्वा भयेन च प्रव्यथितं मनो मे तथैव मे दर्शय देवरूपं प्रसीद देवेश जगन्निवास किरीटिनं गतिनं चक्रहस्तम् इच्छामि त्वान् द्रष्टुमगं तथैव तेनैव रूपेण चतुर्भुजेन सहस्रभागो भव विश्वमूर्ते श्रीभगवानुवाच मया प्रसन्नेन तवार्जुनेतं रूपं परं दर्शितमात्मयोगात् तेजोमय विश्वमनन्तमात्यं यन्मे त्वदन्येन न दृष्टपूर्वम् न वेदयज्ञात् ययनैर्न तानैः न च क्रियाभिर्न तपोवृत्रैः एवं रूपश्चक्य अकर्णिर्लोके द्रष्टुं त्वदन्तेय गुरुप्रवीर माथे व्यथा मा च विमूढभावग दृष्ट्वा रूपं घोरमित्रं ममेतं व्यभेदभिप्रीतमानः पुनस्त्वं तथैव मे रूपमितं प्रभस्य सञ्जय उवाच इत्यर्जुनौ वासुदेवस्ततोक्त्वा स्वकं रूपं दर्शयामास भूयः आश्वासयामास छवितमेनं भूत्वा पुनः सौम्य वपुर्महात्मा अर्जुन उवाच दृष्ट्वेदं मानुषं रूपं तव सौम्यं च जनार्दन इदानीमस्मि संवृत्तः चेताः प्रकृतिं गतः श्रीभगवानुवाच सुदुर्दर्शमितं रूपं दृष्ट्वा नसि यन्मम देवा अव्यस्य रूपस्य नित्यं दर्शनकाङ्क्षिणः नागौ वेदैर्न तपसा न दानेन न चे जयया शक्य एव वितो द्रष्टुं दृष्टवानसि मायथा भक्त्या त्वनन्या शक्यग अहमेव विदोऽर्जुन नातुं द्रष्टुं च तत्त्वेन प्रवेष्टुं च परन्तप मत्कर्म कृन्मत्परमः मद्भक्तः सङ्गवर्जितः निर्वैरः सर्वभूतेषु यः मामेति पाण्डव
ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे विश्वरूपदर्शनयोगो नाम एकदशोऽध्यायः। ॐ श्री परमात्मने नमः। अथ द्वादशोऽध्यायः भक्तियोगः। अर्जुन उवाच एवं सततयुक्ता ये भक्तास्त्वां पर्युपासते ये चाप्यक्षरमव्यक्तं तेषां के योगवित्तमाः। श्रीभगवानुवाच मय्यावेश्य मनो ये मां नित्ययुक्ता उपासते श्रद्धया परयोपेताः ते मे युक्ततमा मताः। ये त्वक्षरमनिर्देश्यम् अव्यक्तं पर्युपासते सर्वत्र गमचिन्त्यं च कूटस्थमचलं ध्रुवं सन्नियम्येन्द्रियग्रामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः। क्लेशोऽधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि गतिर्दुःखम् देहवत्प्रवाप्यते ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः अनन्येनैव योगेन मां ध्यायन्त उपासते तेषामहं समुद्धर्ता मृत्युसंसारसागरात् भवामि न चिरात् पार्थ मय्यवेशितचेतसाम् मय्येव मन आतस्व मयि बुद्धिं निवेशय निवशिष्यसि मय्येव अत ऊर्ध्वन्न संशयः। अत चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततः मामिच्छाप्तुं धनञ्जय अभ्यासेऽप्यसमर्थोऽसि मत्कर्म परमो भव मत्तमभिकर्माणि कुर्वन् सिद्धिमवाप्स्यसि अतैतप्यशक्तोऽसि कर्तुं मद्योगमाश्रितः सर्वकर्मफलत्यागं ततः कुरु यतात्मवान् श्रेयो हि नानमभ्यासात् नानाध्यानौ विशिष्यते ध्यानात् कर्मफलत्यागः त्यागाश्चान्तिरनन्तरम् अद्वेष्टा सर्वभूतानां मैत्रः करुण एव च निर्ममो निरहङ्कारः समदुःखसुखक्षमी सन्तुष्टः सततं योगी यथात्मा दृढनिश्चयः मय्यर्पितमनो बुद्धिः यो मद्भक्तः स मे प्रियः। यस्मान्नो द्विजते लोकः लोकान्नो द्विजते क्षयः हर्षामर्षभयोद्वेगैः मुक्तो यः च मे प्रियः। अनेवेक्षुषी दक्षग उदासीनो गतव्यतः सर्वारम्भ परित्यागी
यो मद्भक्तः स मे प्रियः यो न हृष्यति न द्वेष्टि न चोत्सति न काङ्क्षति शुभाशुभपरित्यागी भक्तिमान् यः स मे प्रियः शमः शत्रौ च मित्रे च तथा मानापमानयोः शीतोष्णसुखदुःखेषु समः सङ्गविवर्जितः तुतिर्मौनी सन्तुष्टा येन केनचित् अनिकेतस्थिरमतिः भक्तिमान् मे प्रियो नरः ये तु धर्म्यामृतमिदं यथोक्तं पर्युपासते श्रद्धाधानमत्परमाः भक्तास्तेतीव मे प्रियाः। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुनसंवादे द्वादशो भक्तियोगो नाम द्वादशोऽध्यायः। सर्वं श्रीकृष्णार्पणम्।